वयम् अस्माकं पाठ्यपुस्तके विद्यमानं चतुर्थं पाठं पश्यामः। तस्य शीर्षकम् अस्ति अमूल्यं कमलम् इति। एषः पाठः भगवतः बुद्धस्य जीवने आधारितः अस्ति। पाठस्य शीर्षकविषये वयम् अधिकं जानीमः। तत्र अमूल्यम् इति शब्दः दृश्यते। तस्य विग्रहः अस्ति अविद्यमानं मूल्यं यस्य तत् इति। एषः नञ्यबहुव्रीहिः समासः अस्ति। यस्य मूल्यं तावत् अधिकं वर्तते येन वयं तत् गणयितुं न शक्नुमः, तस्य संज्ञा अस्ति अमूल्यम् इति। अमूल्यम् इति कमलपदस्य विशेषणं। तेन शीर्षकस्य अर्थः भवेत् तादृशं कमलं यस्य मूल्यं वयं गणयितुं न शक्नुमः, तावत् अधिकं मूल्यम् अस्ति तस्य कमलस्य। इदानीं वयं गौतमबुद्धस्य विषये अधिकं जानीमः। गौतमबुद्धस्य जन्म ख्रीस्तपूर्वं 5मे शतके अभवत्। तस्य पितुः नाम आसीत् शुद्धोधनः इति। तस्य मातुः नाम आसीत् मायादेवी इति। गौतमबुद्धस्य जन्म लुम्बिनी इत्यस्मिन् स्थाने अभवत्। एतत् स्थानम् इदानीं नेपालदेशे वर्तते। तस्य पूर्वतननाम आसीत् सिद्धार्थः इति। सिद्धार्थस्य वासः शुद्धोधनस्य राजधान्यां कपिलवस्तु इति नगर्याम् आसीत्। सिद्धार्थः जीवने विद्यमानं दुःखं दृष्ट्वा वैराग्ययुक्तः जातः। दुःखस्य निवारणार्थं ज्ञानप्राप्तिः इत्येषः उपायः वर्तते इति तेन ज्ञातं। तस्य ज्ञानस्य प्राप्त्यर्थं सः गृहं त्यक्त्वा गतवान्। सः भृशम् अटितवान्, तपश्चर्यां कृतवान्। अनन्तरं बोधगया इत्यत्र एकस्य अश्वत्थवृक्षस्य अधः यदा सः ध्यानमग्नः अभवत्, तदा तस्य ज्ञानोदयः जातः। ज्ञानोदयात् अनन्तरं सः बुद्धः अथवा गौतमबुद्धः इति नाम्ना प्रसिद्धः अभवत्। काश्याः समीपे सारनाथः इति एकं स्थानं विद्यते। तत्र ज्ञानप्राप्तेः अनन्तरं तेन प्रथमः उपदेशः दत्तः। अनन्तरं सः धर्मप्रचारार्थम् आभारतम् अटितवान्। तेन बौद्धधर्मस्य प्रवर्तनं कृतं, तथा च धर्मचक्रस्य अपि प्रवर्तनं तेन कृतं। गौतमबुद्धः भारते ये तत्त्वचिन्तकाः आसन् तेषु अन्यतमः वर्तते। बुद्धेन शान्तिसन्देशः सर्वत्र प्रसारितः। वयसः 80तमे वर्षे कुशीनगरम् इत्यत्र तस्य महानिर्वाणम् अभवत्। पाठे भगवतः बुद्धस्य जीवने घटिता एका घटना वर्णिता अस्ति। प्रथमं वयं पाठस्य वाचनं कुर्मः। तत् वाचनं सन्धिसहितं तथा च सन्धिविग्रहं कृत्वा भविष्यति। आसीत् सुदासः नाम कश्चित् उद्यानपालः। तस्य तडागे कदाचित् सति अपि शिशिरऋतौ एकं पद्मं व्यकसत्। व्योम्नि इव बालसूर्यबिम्बम्। सोऽचिन्तयत्, सः अचिन्तयत्, अहो महिमा परमात्मानः यदेतादृशे काले अतिशीते विभूषितो मे
विभूषितः मे तडागः एतस्य सरसिजस्य विकासेन एतत् सरसिजं विक्रीयाहं विपुलं धनं प्राप्नुयाम् इति। एवं संचिन्त्य सः तत् विक्रेतुं राजसद्मनः पुरतः स्थितः। अत्रान्तरे तेनैव अध्वना कश्चित् श्रीमान् सार्थवाहः समायातः। सः अवदत्, भद्र, भगवान् सुगतः सम्प्रति एतस्मिन् नगरे वसति। महात्मनः तस्य पूजार्थम् इदं कमलम् अभ्यर्थये। तत् कियता मूल्येन ददासि? उद्यानपालः अब्रवीत्, एकेन सुवर्णनाणकेन। अथ सः सार्थवाहः यावत् तत् कमलं क्रेतुम् इच्छति तावदेवापरो धनवान् श्रेष्ठी अपि सुगतदर्शनार्थं गच्छन् तत्र समुपस्थितः। नीरजमूल्यं पृच्छन्तं तं श्रेष्ठिनम् उद्यानपालः अब्रूत, एषः महाभागः एकं सुवर्णनाणकम् एतस्य अर्थे दातुम् इच्छति। श्रेष्ठी अगदत्, अहं 10 सुवर्णनाणकानि यच्छामि। सार्थवाहः अभणत्, अहं 100 सुवर्णनाणकानि प्रयच्छामि। तयोः विवादं श्रुत्वा सुदासः व्यमृशत्, यस्य कृते एतौ कमलम् एतत् क्रेतुम् इच्छतः नूनं स सुगत एवाधिकतमं, सः सुगतः एव अधिकतमं मूल्यं मह्यं दद्यात् इति। अतः स उद्यानपालस्तावभाषत, सः उद्यानपालः तौ अभाषत। नैतद्भो विक्रेतुमिच्छामि इति, न एतत् भोः विक्रेतुम् इच्छामि इति। एतस्मिन् भागे विद्यमानाः सन्धयः एवं सन्ति। कश्चित् उद्यानपालः, प्रथमः शब्दः अस्ति कश्चित्, अनन्तरशब्दः अस्ति उद्यानपालः। कश्चित् इत्यस्य अन्ते यः तकारः अस्ति ततः अग्रे उ इति स्वरः विद्यते, तेन तकारस्य स्थाने दकारः आगच्छति, तेन सन्धिः भवति कश्चित् उद्यानपालः इति। शिशिरऋतावेकम् इत्यत्र प्रथमः शब्दः अस्ति शिशिरऋतौ, अपरः शब्दः अस्ति एकं। वस्तुतः शिशिरऋतौ इत्यत्रापि एकः सन्धिः भवितुम् अर्हति, शिशिरऋतौ इति सः सन्धिः भवेत्, तथापि अवगमनार्थं सुलभं भवेत् इत्यर्थं सः सन्धिः अत्र न दत्तः अस्ति। शिशिर तथा ऋतौ एतयोः शब्दयोः मध्ये एका सूक्ष्मरेखा दृश्यते। व्योम्नीव इत्यस्य विग्रहः अस्ति व्योम्नि तथा च इव। तत्र उभयत्र इकारः अस्ति। व्योम्नि इत्यस्य अन्ते विद्यमानः ह्रस्वः इकारः, अनन्तरम् इव पदस्य आदौ विद्यमानः ह्रस्वः इकारः। उभयोः मेलनेन इकारः दीर्घः भवति, तेन व्योम्नीव इति सन्धिः दृश्यते। काले अतिशीते एतस्मिन् शब्दे प्रथमः शब्दः अस्ति
कालशब्दस्य सप्तमी विभक्तिः काले इति। अनन्तरशब्दः अस्ति अतिशीते। तत्र अतिशीते इत्यस्य शब्दस्य आदौ विद्यमानः अकारः अवग्रहचिह्नेन सन्धौ दर्शितः अस्ति। विक्रीयाहम् इत्यत्र प्रथमः शब्दः अस्ति विक्रीय, अनन्तरशब्दः अस्ति अहम् इति। सम्प्रत्येतस्मिन् नगरे इत्यस्मिन् सन्धौ प्रथमः शब्दः अस्ति सम्प्रति, एषः ह्रस्व इकारान्तः अस्ति इति अवधेयम्। अनन्तरशब्दः अस्ति एतस्मिन्, तृतीयः शब्दः अस्ति नगरे इति। तावदेवापरो धनवान् इत्यत्र प्रथमः शब्दः अस्ति तावत्, अनन्तरशब्दः अस्ति एव, अनन्तरम् अपरः, अन्तिमशब्दः अस्ति धनवान्। तावदेवापरो धनवान्। उद्यानपालस्तावभाषत, प्रथमः शब्दः अस्ति उद्यानपालः, द्वितीयः अस्ति तौ, तृतीयः अस्ति अभाषत। तौ अभाषत इत्यनयोः मध्ये अयादिसन्धिः विद्यते। तेन तौ इत्यस्य अन्ते यः औकारः अस्ति तस्य आव् इति रूपान्तरणं भवति। ताव् इति जाते अनन्तरम् अभाषत इत्यस्य आद्यः अकारः तस्य मेलनेन तावभाषत इति सन्धिः भवति। अतः सम्पूर्णः सन्धिः अस्ति उद्यानपालस्तावभाषत इति। नैतद्भो विक्रेतुमिच्छामि, प्रथमः शब्दः न, अधिकम् एतत्, अनन्तरं भोः, भोः इत्यत्र विसर्गः अस्ति, तस्य लोपः सन्धौ जातः अस्ति। अनन्तरशब्दः अस्ति विक्रेतुं, तथा च अन्तिमशब्दः अस्ति इच्छामि इति। इदानीम् अस्मिन् भागे विद्यमानान् शब्दान् वयं पश्यामः। प्रथमः शब्दः अस्ति उद्यानपालः इति। एषः उपपदतत्पुरुषसमासः अस्ति। तस्य विग्रहः भवति उद्यानं पालयति इति। यः उद्यानस्य रक्षणं करोति, वृक्षान् वर्धयति, तस्य संज्ञा अस्ति उद्यानपालः इति। शिशिरऋतौ, एतयोः शब्दयोः मध्ये एका लघुरेखा स्थापिता अस्ति। तत् अवगमनार्थं विद्यते। तथापि एषा लघुरेखा अपाकृता चेत् तयोः शब्दयोः सन्धिः भवति शिशिरर्तौ इति। एषः एकः समासः अपि अस्ति। शिशिरः इति ऋतोः विशिष्टं नाम, विशेषनाम अस्ति, तथा च ऋतुः इति सामान्यनाम। अतः शिशिरः नाम ऋतुः, एवं प्रकारेण तस्य विग्रहः क्रियते। इदानीमेव अहम् उक्तवान् शिशिरः इति विशेषनाम अस्ति, ऋतुः इति सामान्यनाम अस्ति। अतः एतस्य समासस्य नाम भवति सम्भावनापूर्वपदः कर्मधारयः। एतस्य अपरं नाम अस्ति विशेषणां सामान्यनां कर्मधारयः। शिशिरऋतौ अथवा शिशिरऋतौ इत्येषा शिशिरऋतुशब्दस्य सप्तमी विभक्तिः अस्ति। सा सप्तमी विभक्तिः तत्सर्वनाम्नः तस्मिन् इति सप्तम्यन्तपदेन आवरणे दत्ता अस्ति। सत्यपि शिशिरऋतौ इति एका विशिष्टा रचना पूर्वं व्यसने मित्रपरीक्षा इत्यस्मिन् पाठे अपि अस्माभिः एतादृशी रचना दृष्टा अस्ति। तत्र सति अपि शिशिरऋतौ एवं प्रकारेण पदानि सन्ति। सति इति एतत् सत् शब्दस्य सप्तमी एकवचनं, शिशिरऋतु शब्दस्य सप्तमी एकवचनं भवति शिशिरऋतौ इति। सत्यपि शिशिरऋतौ इत्येषा रचना सत्सप्तम्याः रचना इति उच्यते। अत्र सप्तमी विभक्तेः अर्थः अनन्तरम् इति अस्ति।
सामान्यतः सप्तमी विभक्तेः अर्थः विद्यते अधिकरणम् इति, नाम यत्र क्रिया भवति, यस्मिन् समये क्रिया भवति तस्य निर्देशार्थं सप्तमी विभक्तिः सामान्यतः उपयुज्यते। तथापि अत्र सप्तमी विभक्तेः अर्थः विद्यते अनन्तरम् इति। तस्य तडागे सत्यपि शिशिरऋतावेकं पद्मं व्यकसत्। अस्य स्पष्टीकरणम् एवं प्रकारेण भवेत्। तस्य तडागे यद्यपि तदा शिशिर ऋतुः आसीत् तथापि एकं पद्मं व्यकसत्। सत्यपि शिशिर ऋतौ एतस्य स्पष्टीकरणं यद्यपि शिशिर ऋतुः आसीत् तथापि एवं प्रकारेण वयं कर्तुं शक्नुमः। व्यकसत् इत्यत्र वि इति उपसर्गः तथा च कस् इति प्रथमगणीयः परस्मैपदी धातुः अस्ति। तस्य लङ्लकारस्य प्रथमपुरुष एकवचनं व्यकसत् इति भवति। विकसितं जातम् इति तस्य अर्थः। पद्मं व्यकसत्, पद्मस्य विकासः अभवत् इति अर्थः भवति। सरसिजम् इत्येषः शब्दः उपपद तत्पुरुष समासः अस्ति। तत्र प्रथमं पदमस्ति सरस् इति। एतत् नपुंसकलिङ्गपदं, तस्य सप्तमी विभक्तिः भवति सरसि इति। सरसि जायते इति समासस्य विग्रहः। सरसि पदस्य अग्रे ज इति पदं यत् योजितमस्ति तत् जनजाय धातोः रूपम्। अतः तस्य स्थाने जनजाय धातोः लट् रूपम् उपयोजितमस्ति। अतः समासस्य विग्रहः भवति सरसि जायते इति। एतस्य समासस्य अपरः एकः विशेषः अस्ति। तन्नाम सरसि इति पदस्य या सप्तमी विभक्तिः अस्ति तस्याः लोपः समासपदे न दृश्यते। अतः एषः अलुक् समासः इत्यपि उच्यते। तथापि अलुक् समासः कश्चन पृथक् समासः नास्ति। तस्य समासस्य वैशिष्ट्यमस्ति यत् तत्र प्रथमशब्दस्य या विभक्तिः तस्याः लोपः न क्रियते। अतः तस्य नामाभिधानम् अलुक् समासः इति कृतं। तथापि पुनरेकवारमेतत् स्मरणीयम्, अलुक् समासः इति समासस्य पृथक् समासप्रकारः नास्ति। एषः उपपद तत्पुरुष समासः एव। अनन्तरशब्दः अस्ति सार्थवाहः इति। तत्र शब्दद्वयं विद्यते। सार्थः इति शब्दः अस्ति। तस्य विग्रहः भवति अर्थेन सह वर्तते इति। अर्थपदस्य अर्थः अत्र धनम् इति। धनेन सह वर्तते इति। एषः सह बहुव्रीहिः समासः। सार्थः इति व्यापारीजनानां यः गणः अस्ति, यः नगरं प्रति गत्वा व्यापारं करोति, तस्य नाम अस्ति सार्थः इति। सार्थं वहति इति इत्येषः अपरः समासः अस्ति। एषः उपपदतत्पुरुषः। व्यापारीजनानां गणं यः अत्र तत्र नयति, नाम एतस्य गणस्य यः नेता अस्ति तस्य नाम अस्ति अथवा तस्य संज्ञा भवति सार्थवाहः इति। व्यापारी लोकांचा प्रमुख किंवा नेता असा सार्थवाह शब्दाचा मराठीमध्ये अर्थ होईल। अनंतर शब्दः अस्ति प्राप्नुयाम इति। तत्र प्र अधिकम् आप इति पंचमगणीयः परस्मैपदी धातुः अस्ति। तस्य विधिलिङ्ग् लकारस्य रूपमस्ति प्राप्नुयाम इति। तस्य कर्ता भवति अहम्, अहं प्राप्नुयाम, अहं लभेय इति तस्य अर्थः भवति। समायात इति विशेषणमस्ति। तत्र सम तथा च आ इति उपसर्गद्वयम्, अनन्तरं या इति धातुः भवति। एषः द्वितीयगणीयः परस्मैपदी धातुः। तस्य क्तान्तं रूपं, क्त प्रत्ययान्तं रूपं समायात इति।
या धातोः अर्थः अस्ति गमनं, तथापि सम तथा आ इति उपसर्गद्वयस्य योजनेन तस्य अर्थः भवति आगमनं। समायातः इत्यस्य अर्थः आगतः इति भवेत्। पूजार्थम् इत्येषः अपि एकः समासः अस्ति। तत्र प्रथमपदस्य चतुर्थी विभक्तिः विग्रहे कृता दृश्यते, अतः विग्रहः भवति पूजायै इदम्। एवम् एषः चतुर्थी तत्पुरुषसमासः अस्ति। समासे यत् अर्थम् इति पदमस्ति तस्य रूपान्तरणं समासस्य विग्रहे इदं पदे जातम् इति दृश्यते। अभ्यर्थये इत्यस्मिन् रूपे अभि तथा च अर्थ एवं प्रकारेण धातुः अस्ति। अभि इति उपसर्गः, अर्थ इति धातुः। एषः दशमगणीयः आत्मनेपदी धातुः अस्ति। तस्य लट् लकारस्य उत्तमपुरुषस्य एकवचनं भवति अभ्यर्थये। एतस्य अपि कर्ता अस्ति अहम्, अहम् अभ्यर्थये, अहं विज्ञापनां करोमि इति तस्य अर्थः। अनन्तरशब्दः अस्ति श्रेष्ठिन् इति। एतस्य अन्ते इन् इति दृश्यते, अतः एषः इन्नन्तशब्दः इति वदन्ति। एषः पुल्लिङ्गशब्दः अस्ति। एतस्य अपि अर्थः व्यापारी इत्येव अस्ति। व्यमृशत् इत्यस्मिन् क्रियापदे वि इति उपसर्गः तथा च मृष् इति षष्ठगणीयः परस्मैपदी धातुः अस्ति। चिन्तनं, विचारः इति एतस्य धातोः अर्थः। तस्य धातोः लङ्लकारस्य प्रथमपुरुष एकवचनम् अस्ति व्यमृशत् इति। सरसिजं, नीरजं, कमलं, पद्मम् इत्यादयः नैके शब्दाः पाठे आगताः। एतानि सर्वाणि कमलनामानि सन्ति। नाम कमलशब्दस्य समानार्थकाः एते सर्वे शब्दाः। अनन्तरं पाठे केचन शब्दाः स्थूलाक्षरैः तथा च पाटलवर्णेन मुद्रिताः दृश्यन्ते। उदाहरणार्थं महिमा, परमात्मानः, राजसद्मनः, अध्वना, श्रीमान्, भगवान् एवं प्रकारेण एते शब्दाः सन्ति। एतेषु केषुचित् शब्देषु नकारान्त प्रातिपदिकानि सन्ति। तानि प्रातिपदिकानि महिमन्, परमात्मन्, व्योमन्, राजसद्मन्, अध्वन्, महात्मन् एवं प्रकारेण विद्यन्ते। केषुचित् शब्देषु तकारान्त प्रातिपदिकानि सन्ति। श्रीमत्, भगवत्, धन्वत् एवं प्रकारेण। एतस्यां दशमकक्षायाम् अस्माभिः एतेषां शब्दानां नूतनतया अध्ययनं करणीयम् अस्ति। अस्माकं यत् भाषासूत्रं प्रथममस्ति तत्र एतेषां शब्दानां रूपाणि दत्तानि भवन्ति। पाठे गच्छन् तथा पृच्छन्तम् एते शब्दाः अपि नूतनाः शब्दाः दृश्यन्ते। तत्र गच्छन् अथवा पृच्छन्तम् एतयोः शब्दयोः मूलप्रातिपदिकानि सन्ति गच्छत्, पृच्छत् एवं प्रकारेण। एते अपि तकारान्तशब्दाः, तथापि तेषां विभक्तिरूपाणि भवन्ति गच्छन् अथवा पृच्छन्तम् इति। अत्र नकारान्तप्रातिपदिकानि सन्ति इति न चिन्तनीयम्। इदानीं वयं पाठस्य अर्थं ज्ञातुं प्रयत्नं कुर्मः। कश्चित् उद्यानपालः आसीत्, उद्यानस्य पालकः आसीत्। उद्यानपालः इत्यस्य कृते मालाकारः इत्यपि शब्दः, समानार्थकशब्दः उपयुज्यते। मराठीमध्ये माळी इति वदामः। तस्य नाम आसीत् सुदासः इति। तस्य उद्याने एकः तडागः आसीत्।
एकः सरोवरः आसीत्। तस्मिन् सरोवरे एकं पद्मं व्यकसत्, एकं पद्मं विकसितम् अभवत्। तदा शिशिरऋतुः आसीत्। वयं सर्वे जानीमः यत् शिशिरऋतुः अत्यन्तं शीतः ऋतुः अस्ति। तस्मिन् ऋतौ पुष्पाणि न विकसन्ति। शीतकारणात् पुष्पाणि वृक्षेषु न सन्ति। तथापि एतस्य तडागे शिशिरऋतौ पद्मस्य विकासः जातः। तत्पद्मम् अत्यन्तं तेजस्वी दृश्यते स्म। तस्य कृते बालसूर्यबिम्बस्य उपमा लेखकेन दत्ता अस्ति। व्योमन् इति शब्दः अस्ति, तस्य अर्थः अस्ति आकाशः इति। व्योम्नि इति सप्तमी विभक्तिः, तस्य अर्थः अस्ति आकाशे। यथा आकाशे प्रातःकालीनं बालसूर्यस्य बिम्बं नाम मण्डलं दृश्यते, तत् यावत् तेजस्वी अस्ति तावत् तेजस्वी सुन्दरं पद्मं तस्य तडागे विकसितम् अभवत्। तदा सः अचिन्तयत्, एषः ईश्वरस्य कृपा एव अस्ति, अहो महिमा परमात्मानः। एतादृशे अतिशीते काले यत्र पुष्पस्य विकासस्य शक्यता एव नासीत्, तस्मिन् काले मम तडागे एतत् कमलं विकसितम् अभवत्। अतः एषः ईश्वरस्य कृपा एव, ईश्वरस्य महिमा एव। इदानीम् एतस्मिन् काले अन्यत्र कुत्रापि पद्मं न उपलभ्येत। अतः यदि अहम् एतस्य विक्रयणं करोमि तदा अहं विपुलं धनं प्राप्नुयां, विपुलं धनं लभेय इति तेन चिन्तितम्। एवं प्रकारेण चिन्तयित्वा सः पद्मं विक्रेतुं राजप्रासादस्य पुरतः स्थितः। तत्र एकः श्रीमान् सार्थवाहः आगच्छति। सार्थवाहपदस्य अहम् अर्थमुक्तवान्, व्यापारीजनानां प्रमुखः। सः तत्र आगतः। तेन पृष्टम्, एतस्य मूल्यं कियत् अस्ति? अहं भगवतः सुगतस्य दर्शनार्थं गच्छन् अस्मि। भगवान् सुगतः, सुगतः इति बुद्धस्य एव अपरं नाम। सः इदानीं सम्प्रति अथवा सद्यः एतस्मिन्नेव नगरे वासं करोति। तस्य दर्शनार्थम् अहं गच्छन् अस्मि। तस्य पूजार्थम् इदं कमलम् अहम् अभ्यर्थये। अहम् इच्छामि एतत् कमलं, तर्हि एतस्य मूल्यं वदतु इति। उद्यानपालेन उक्तम्, एतस्य कृते एकं सुवर्णनाणकं ददातु इति। सार्थवाहः यदा तस्य कमलस्य क्रयणार्थं सिद्धः आसीत्, तावदेव अपरः एकः धनवान् श्रेष्ठी, श्रेष्ठी इत्यस्य अपि अर्थः व्यापारी इत्येव, सः अपि तेन एव मार्गेण भगवतः बुद्धस्य दर्शनार्थं गच्छन् आसीत्। सः तत्र आगत्य उपस्थितः अभवत्। तेन अपि कमलस्य मूल्यं पृष्टं। तदा उद्यानपालेन उक्तम्, एषः सार्थवाहः मह्यम् एकं सुवर्णनाणकं दातुं सिद्धः अस्ति। भवान् कियत् दास्यति? तर्हि श्रेष्ठी उक्तवान्, अहं 10 सुवर्णनाणकानि यच्छामि। पूर्वमेव क्रयणार्थं सिद्धः सार्थवाहः एतद् दृष्ट्वा ईर्ष्यालुः अभवत्। तदा तेन देयं मूल्यं वर्धितं। सः उक्तवान्, अहं 100 सुवर्णनाणकानि प्रयच्छामि एतस्य कृते। एवं प्रकारेण उभयोः मध्ये कमलस्य क्रयणार्थं स्पर्धा समुत्पन्ना। विवादः जातः तयोः मध्ये। तं विवादं श्रुत्वा सुदासेन विचारः कृतः। सुदासः व्यमृशत् नाम सुदासेन विचारः कृतः।
यस्य भगवतः बुद्धस्य अथवा सुगतस्य कृते एतत् कमलम् इच्छतः सः सुगतः एव एतयोः अपेक्षया अधिकं धनवान् स्यात्, सः एव मह्यम् अधिकतमं मूल्यं दद्यात्। अतः तस्य मनसः परिवर्तनं जातम्। इदानीं सः अवदत्, भोः, अहम् एतत् कमलं न विक्रेतुम् इच्छामि इति। मम इच्छा एव नास्ति, अहम् एतस्य कमलस्य विक्रयणम् इदानीं न करोमि इति सः उक्तवान्। एते केचन प्रश्नाः सन्ति, एतेषाम् उत्तराणि यच्छन्तु। उद्यानपालस्य नाम किम् आसीत्? तस्य तडागे कमलं कदा व्यकसत्? शिशिरऋतुः कीदृशः कालः? शिशिरऋतौ कमलानि नित्यं विकसन्ति। एतत् विधानं सत्यम् उत असत्यम्? कमलं कीदृशम् आसीत्? नाम कमलस्य कृते का उपमा दत्ता अस्ति? कमलं विक्रेतुं सः सुदासः कुत्र अतिष्ठत्? कः कम् अवदत् तत् कियतामूल्येन दास्यसि? सुदासेन कमलस्य किं मूल्यं कथितम्? श्रेष्ठी कियत् मूल्यं दातुं सिद्धः आसीत्? सार्थवाहः अन्ते कियत् मूल्यं दातुं सिद्धः अभवत्? उद्यानपालः केन हेतुना अहं न एतत् विक्रेतुम् इच्छामि इति उक्तवान्?